अभिवादये अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। कोलकाता बलात्कार हत्या प्रकरणम् अवलम्ब्य अधिदेशं प्रवर्तमानं चिकित्सकानां पिधानं। चिकित्सालयेषु आपत्सेवाम् अतिरिच्य सर्वाः सेवाः अहोरात्रं घोषिताः पिनद्धाः। चिकित्सालयानां च सुरक्षायै IMA इति संस्थानेन उपस्थापिताः 5 अभियाचनाः। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य अध्यक्षतायां भारते आयोजयिष्यते तृतीयं वॉइस ऑफ ग्लोबल साउथ इति शिखरसम्मेलनायोजनम्। जलवायुपरिवर्तनं समेत्य विश्वसम्मुखं कठिनसमाह्वानानि आलक्ष्य भविष्यति चर्चा। भारतीय जनता पार्टी इति दलस्य राष्ट्रिय पदाधिकारिणां मन्त्रणा अद्य दलाध्यक्षस्य JP नड्डा इत्येतस्य अध्यक्षतायाम् आयोजयिष्यमाणं संघटनात्मकं निर्वाचनम् अथ विधानसभा निर्वाचनम् आलक्ष्य भवेत् चर्चा। प्रधानमन्त्री नरेन्द्र मोदी इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्यनेन समं सम्भाषितवान्। पश्चिमैशिया क्षेत्रे संघर्षावसानार्थम् उक्तवान्। बन्धकानां मुक्तिम् अथ युद्धविराम विषयम् अवलम्ब्य समाचरिता चर्चा। क्रीडावार्तायां पेरिस नगरे आयोजयिष्यमाणायै ऐषमः पैरालम्पिक प्रतियोगितायै 84 क्रीडकसमन्वितं भारतीयं दलं सम्प्रेषितं गतम्। ऑगस्ट मासस्य 28 दिनाङ्कतः समारब्धा स्यात् पैरालम्पिक इति प्रतियोगिता। साम्प्रतं वार्ताः विस्तरेण। कोलकाता बलात्कार हत्या प्रकरणम् अवलम्ब्य अधिदेशं चिकित्सकानां पिधानं प्रवर्तमानम् अस्ति। चिकित्सालयेषु आपत्सेवाम् अतिरिच्य सर्वाः सेवाः पिनद्धाः घोषिताः। अवधेयं यत् चिकित्सालयानां च सुरक्षायै IMA इति संस्थानेन 5 अभियाचनाः उपस्थापिताः सन्ति। भारतम् अद्य वॉइस ऑफ ग्लोबल साउथ इत्येतस्य तृतीय शिखरसम्मेलनस्य आभासीयमाध्यमेन आतिथ्यं कुर्यात्। प्रधानमन्त्रिणः नरेन्द्र मोदी इत्येतस्य अध्यक्षतायाम् आयोजयिष्यमाणस्य एतस्य शिखरसम्मेलनस्य विषयः अस्ति सततभविष्यस्य कृते शक्तं वैश्विकदक्षिणम् इति। विदेशमन्त्रालयानुसारं शिखरसम्मेलने सर्वे अपि वैश्विकदक्षिणदेशाः भागं ग्रहीतुम् आमन्त्रिताः सन्ति। सम्मेलनम् एतत् संघर्ष, खाद्योर्जा, सुरक्षा, संकट, जलवायु परिवर्तनादीनां विषये मञ्चरूपेण कार्यं करिष्यति। अत्र शिखरसम्मेलने वैश्विकदक्षिणदेशेभ्यः विशेषतया विकासक्षेत्रेषु विमर्शः भवेत्। भाजपेति दलस्य राष्ट्रियपदाधिकारिणाम् अद्य नवदिल्ल्याम् उपवेशनं भवेत्। भाजपादलस्य मुख्यालये दलाध्यक्षस्य JP नड्डा इत्येतस्य अध्यक्षतायाम् एतत् उपवेशनम् आयोज्यते। एतस्मिन् उपवेशने दलस्य सदस्यताभियानस्य संघटनात्मक निर्वाचनानाम् आगामि विधानसभा निर्वाचनानां च सज्जता विषये चर्चा भवेत्। भाजपेति दलस्य राष्ट्रियाधिकारिणः, दलस्य प्रदेशाध्यक्षाः, विभिन्नराज्येषु दलस्य प्रभारी सचिवाः अथ अन्ये नेतारः अपि उपवेशने भागं गृह्णन्ति। ध्येयं यत् लोकसभा निर्वाचनानन्तरं भाजपेति दलस्य पदाधिकारिणाम् एतदुपवेशनं महत्त्वपूर्णम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी इस्राएल देशस्य प्रधानमन्त्रिणा बेंजामिन नेतन्याहू इत्यनेन समं दूरभाषमाध्यमेन सम्भाषितवान्। अत्रान्तरे सः इस्राएल देशस्य प्रधानमन्त्रिणम् उक्तवान् यत् पश्चिमैशिया क्षेत्रे संघर्षावसानम् आवश्यकम् अस्ति। सहैव नेतृद्वयेन बन्धकानां मुक्तिम् अथ युद्धविराम विषयम् अपि अवलम्ब्य चर्चा समाचरिता। प्रधानमन्त्रिणः नरेन्द्र मोदिनः अध्यक्षतायां गतदिने केन्द्रीयमन्त्रिमण्डलेन अनेके महत्त्वपूर्णाः निर्णयाः विहिताः। निर्णयानां विषये सूचयन् केन्द्रीयमन्त्री अश्विनी वैष्णवः अवदत् यत् बेङ्गलूरु, ठाणे, पुणे नगरेषु 3 मेट्रो परियोजनाः अनुमोदिताः सन्ति। एतदतिरिक्तं पश्चिमबङ्गालस्य बागडोगरा इत्यत्र अथ बिहारस्य बिहटा इत्यत्र नूतनविमानस्थानकाय स्वीकृतिः प्रदत्ता।
सममेव मन्त्रिमण्डलेन बेंगलुरु मेट्रो रेल परियोजनायाः तृतीयचरणाय स्वीकृतिः अपि प्रदत्ता अस्ति इति सूचितवान्। आज बेंगलोर मेट्रो का फेज 3 सैंक्शन हुआ है 15,600 करोड़ रुपीस में। प्रधानमंत्री श्री नरेंद्र मोदी जी ने मिडिल क्लास पे हमेशा ध्यान दिया है और मिडिल क्लास के लिए मेट्रो एक बहुत ही अफोर्डेबल और कंफर्टेबल और सेफ ट्रांसपोर्टेशन का माध्यम है। ओवरऑल बेंगलोर के लिए दिस थर्ड फेज मेट्रो विल प्रोवाइड अ वेरी सीमलेस कनेक्टिविटी। तीनों को मिला देने से आज का प्रोजेक्ट 44.65 किलोमीटर्स का है, विच इज़ अ वेरी लार्ज प्रोजेक्ट, और टोटल 15,611 करोड़ रुपीस का इसमें इन्वेस्टमेंट होगा। एतदितिरिक्तं मन्त्रिमण्डलेन ठाणे इंटीग्रल रिंग मेट्रो रेल परियोजनायै अपि स्वीकृतिः प्रदत्ता अस्ति। 212 कोटि रूप्यकाणां व्ययेन अस्य रेलमार्गस्य निर्माणं भविष्यति। 29 किलोमीटर मितदीर्घः च भविष्यति, यस्मिन् 22 स्थानकानि भविष्यन्ति। सेकेंड आज प्रोजेक्ट मेट्रो का अप्रूव हुआ है ठाणे सिटी में। ठाणे महाराष्ट्र का वन ऑफ द फास्टेस्ट ग्रोइंग सिटीज़ है और ठाणे के आसपास का कंप्लीट एरिया एक बड़े इंडस्ट्रियल और कमर्शियल हब की तरह डेवलप हो रहा है। इसमें ठाणे इंटीग्रल रिंग मेट्रो एट एन इन्वेस्टमेंट ऑफ 12,260 करोड़ रुपीस, 12,200 करोड़ रुपए के इन्वेस्टमेंट पे आज माननीय प्रधानमंत्री श्री नरेंद्र मोदी जी की अध्यक्षता में कैबिनेट ने अप्रूव किया है और इसको जो महाराष्ट्र गवर्नमेंट और सेंट्रल गवर्नमेंट ऑफ इंडिया की जॉइंट वेंचर कंपनी है महा मेट्रो, वो इसको एग्जीक्यूट करेगी। बांग्लादेशस्य प्रशासनेन मुख्यः परामर्शदः मोहम्मद यूनुस इत्येषः प्रधानमन्त्रिणा नरेंद्र मोदी इत्यनेन समं सम्भाषितवान्। तेन सह कृते वार्ताविषये प्रधानमन्त्री एक्स इति सामाजिके सञ्जालपटले लिखितवान् यत् बांग्लादेशस्य प्रशासनस्य मुख्यः परामर्शदः प्रोफेसर मोहम्मद यूनुस इत्येतस्य दूरभाषं प्राप्तवान्। प्रवर्तमानस्थितिमालक्ष्य विचारादानप्रदानं समाचरितम्। लोकतान्त्रिक स्थिर शान्तिपूर्ण प्रगतिशील बांग्लादेशाय भारतस्य समर्थनं पुनरुदीरितम्। सः बांग्लादेशे निवसतां हिन्दूनाम् अथ अन्येषामपि समेषाम् अल्पसंख्यकानां नागरिकाणां सुरक्षायै आश्वासितवान्। निर्वाचनायोगेन जम्मूकश्मीर हरियाणा इति प्रदेशद्वये अपि आगामिनं विधानसभा निर्वाचनम् अवलम्ब्य दिनाङ्कः समुद्घोषितः। मुख्य निर्वाचनायुक्तः राजीव कुमारः सूचितवान् यत् जम्मूकश्मीरे 3 चरणेषु सेप्टेम्बर् मासस्य 18, 25 दिनाङ्कयोः अथ अक्टोबर् मासस्य 1 दिनाङ्के मतदानानि आयोजयिष्यन्ते। तत्रैव निर्वाचनपरिणामाः अक्टोबर् मासस्य 4 दिनाङ्के घोषयिष्यन्ते। तत्रैव हरियाणा राज्ये विधानसभायाः 90 आसनेषु एकस्मिन्नेव चरणे अक्टोबर् मासस्य 1 दिनाङ्के मतदानम् अनुष्ठास्यते। हरियाणा राज्ये अपि मतगणना अक्टोबर् मासस्य 4 दिनाङ्के भविष्यति इति अवधेयम्। Exactly coinciding with the third phase of J&K, nomination being on 5th of September, last date of making nomination on 12th of September, date of poll 1st October, and date of counting coinciding with J&K on 4th of October, everything to be over on 6th of October. जम्मूकश्मीरे भाजपेति दलस्य प्रभारी तरुण चुग इत्येषः जम्मूकश्मीर विधानसभा निर्वाचन दिनाङ्कानां घोषणानन्तरम् उक्तवान् यत् निर्णयोऽयं स्वागतयोग्यः अस्ति। निर्वाचनायोगेन प्रकाशितस्य एतस्य निर्णयस्य भाजपेति दलं स्वागतं करोति। प्रधानमन्त्रिणः मोदिनः नेतृत्वे अथ केन्द्रीय गृहमन्त्रिणः अमितशाहस्य दूरदर्शि चिन्तनेन च जम्मूकश्मीरवासिनः विशिष्टानुच्छेदात् मुक्तिं प्राप्तवन्तः। जम्मूकश्मीरः विकासपथि अग्रेसरः अस्ति। तत्रैव डेमोक्रेटिक प्रोग्रेसिव आजाद इत्येतस्य दलस्य अध्यक्षः गुलाम नबी आजाद इत्येषः जम्मूकश्मीर विधानसभा निर्वाचनपरायाः घोषणायाः स्वागतं कृतवान्। सः उक्तवान् यत् जम्मूकश्मीरस्य मतदातारः
चिरकालात् प्रदेशे निर्वाचनायोजनं प्रतीक्षन्ते स्म। जम्मू कश्मीर के मतदाता, चाहे वो जम्मू प्रोविंस के हों या कश्मीर के प्रोविंस में हों, 10 साल से इंतज़ार कर रहे हैं कि विधानसभा के इलेक्शन कब हो। हम इन इलेक्शनों का स्वागत करते हैं, चाहे देर से हुए, अभी तो हो गए। इलेक्शन कमीशन का, गवर्नमेंट का, सबका बहुत बहुत शुक्रिया। और हमें पूरी आशा है कि इलेक्शन फ्री और फेयर होंगे। हमें पूरी आशा है कि सिक्योरिटी का बंदोबस्त, वोटर्स का, लीडर्स का, इलेक्शन लड़ने वाले लोगों का, कैंपेन करने वाले लोगों के पूरी सुरक्षा का ध्यान रखा जाए। तत्रैव नेशनल कॉन्फरेंस इति दलस्य नेता उमर अब्दुल्ला इत्येषः अपि जम्मूकश्मीरे विधानसभा निर्वाचनायोजनार्थं दिनाङ्कघोषणायाः स्वागतं कृतवान्। की तरफ से जम्मूकश्मीरे आगामिनं विधानसभा निर्वाचनम् आलक्ष्य दिनाङ्कानां घोषणायाः अनन्तरं कांग्रेस दलस्य नेता गुलाम अहमद मीर इत्येषः कथितवान् यत् जम्मूकश्मीरे विधानसभा निर्वाचनपरं घोषणादिनाङ्कं सुखास्पदम्। लोकतन्त्रत्वेन जम्मूकश्मीरवासिभ्यः दिनमिदं मोदावहम् अस्ति। दलं निर्वाचनायोजनपरायाः घोषणायाः स्वागतं करोति। जनाः अपेक्षानुगुणं प्रशासनस्य चयनार्थम् अवसरं प्राप्स्यन्ति इति। विदेशमन्त्री डॉक्टर एस जयशंकरः मॉरिशस देशस्य नेशनल असेम्ब्ली स्पीकर इति पदासीनं एड्रियन चार्ल्स डुवाल इत्यमुं मिलितवान्। अत्रान्तरे प्रसन्नतां प्रकटयन् विदेशमन्त्री सद्यः एव समाचरितां मॉरिशस देशस्य स्वीयां यात्रां स्मृतवान्। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः वार्ताहरसम्मेलने उक्तवान् यत् वयं बांग्लादेशस्य स्थितौ परिष्कारं कामयामहे, येन तत्र निवसन्तः अल्पसंख्यकाः हिन्दूमतावलम्बिनः सुरक्षिताः भवेयुः। कस्यापि देशस्य नागरिकाणां सुरक्षायाः उत्तरदायित्वं तत्रत्य देशीय प्रशासनस्य स्वयमेव भवति। और मानना है, हम आशा भी है कि जल्दी से जल्दी वहाँ पर नॉर्मलसी आए, ताकि वहाँ पर जो हमारे अल्पसंख्यक के लोग हैं, हिंदू वर्ग के लोग हैं, वो लोग सुरक्षित हों और उनकी सेफ्टी और प्रोटेक्शन का ध्यान दिया जाए। और हम ये भी कहना चाहते हैं, जो मैंने पिछले सप्ताह कहा था, कि ये हर सरकार अपनी उनकी रिस्पॉन्सिबिलिटी होती है, उनकी जिम्मेदारी होती है कि अपने नागरिकों की सुरक्षा वो करें। वार्ताहरसम्मेलनं सम्बोधयन् रणधीर जायसवालः एतदपि सूचितवान् यत् भारत जापान मध्ये 2+2 इति विदेश रक्षा मन्त्रिस्तरीयमन्त्रणायाः तृतीयः क्रमः ऑगस्ट मासस्य 20 दिनाङ्के नवदिल्ल्याम् आयोजयिष्यते। पेरिस नगरे आयोजयिष्यमाणायै ऐषमः पैरालम्पिक प्रतियोगितायै 84 क्रीडकसमन्वितं भारतीयं दलं तत्र प्रेषितं गतम्। ऑगस्ट मासस्य 28 दिनाङ्कतः समारब्धा स्यात् एषा पैरालम्पिक प्रतियोगिता इति अवधेयास्पदम्। वार्तावल्याः समीक्षकाः अत्र भवतः सर्वान् संस्कृतानुरागिजनान् वयं सविनयं स्मारयामः यत् आसन्नप्रायं संस्कृतदिवसावसरम् अभिलक्ष्य वार्तावल्याः नवाङ्कम् अद्य पूर्वतः विनिर्धारिते काले अर्थात् सायं 6:30 भवन्तः द्रष्टुं शक्नुवन्ति। एतस्य च पुनः प्रसारणं रविवासरे प्रातः 7:30 भविष्यति। लघुमित्रं प्रशस्यते। रिक्सा चालकोऽपि सः मया किं वक्तुम् इष्यते सः अवगच्छति स्म। गृहे गृहे त्रिरङ्गः सर्वगृहे त्रिरङ्गः। एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।